ॐ देवतामन्त्राः तत्रादौ शिवमन्त्रः। ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। भैरवनमस्कारमन्त्रः। जे भूतानामधिपतयो अब्बिशिखा साहाकपर्दिनः ते खाग्गुसहस्रयोजने वधन्वानि तन्मसि। विष्णुमन्त्रः। इदं विष्णुर्विचक्रमेत्रेधानि दधे पदम् समूढमस्य पाग्गुसुरे स्वाहा। बगलामुखी मंत्रः। अमीखाञ्चित्तं प्रतिलोभयन्ती गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निर्दहहृत्सु शोकैरन्धेनामित्रास्तमसा सचन्ताम्। ईश्वर निराकार मंत्रः। न तस्य प्रतिमा अस्ति यस्य नाम महद्यशाः हिरण्यगर्भ इत्येखमाहिगुंसीदित्येखा यस्मान्न जात इत्येखाः। सूर्यमन्त्रः। आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सवितारथेना देवो जाति भुवनानि पश्यन्। त्र्यम्बकमन्त्रः। त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ब्रह्ममन्त्रः। ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमताः सुरुचोऽब्बेन आवाह स बुद्ध्या उपमा अस्य विष्ठाः सतश्च जोनिम सतश्च विवाह। स्कन्दमन्त्रः। जदक्रन्दाः प्रथमं जायमान उदयन् समुद्रादुत वा पुरीखात् श्येनस्य पक्षा हरिणस्य बाहु उपस्तुत्यं महि जातन्ते अर्बन्। सर्पमन्त्रः। नमोऽस्तु सर्पेभ्यो जे के च पृथिवीमनु जे अंतरिक्षे जे दिवि तेभ्यः सर्पेभ्यो नमः। हनुमन्मन्त्रः। अस्मे रुद्रामे हना पर्वतासोऽवृत्रहत्ये भरहूतौ सजोखाः जाहाशग्गुंसते स्तुवते धायि पज्र इन्द्रज्येष्ठा अस्माउ अवन्तु देवाः। सप्तर्षिमन्त्रः। सप्त रेखयाः प्रतिहिताः शरीरे सप्त रक्षन्ति सदमप्रमादम् सप्तापाः स्वपतो लोकमीयुस्तत्र जाग्रतो अस्वप्नजौ सत्रसदौ च देवौ। ध्रुवमन्त्रः। ध्रुवक्षितिर्ध्रुवयो निर्ध्रुवासि ध्रुवं जोनिमासीद साधुया उख्यस्य केतुं प्रथमं जुखाणाश्विनाध्वर्जुसादयतामि हत्वा। भूतमन्त्रः। भूतायत्वा नारातयेश्वरभिविख्ये खन्द्रिगुंहन्तान् दुर्जाः
पृथिव्यामुर्वन्तरिक्षमन्वेमि पृथिव्यास्त्वा नाभौ सादयाम्यदित्या उपस्थे गणे हव्यग्गुं रक्ष प्रेतमन्त्रः प्रेताजयता नर इन्द्रो वाह शर्म जच्छतु उग्रावाह सन्तु बाहवो नाध्रेख्या यथा सथ विश्वकर्मा मंत्रः विश्वकर्मन्हविखावर्धनेन त्रातारमिन्द्रमकृणोरवध्यम् तस्मै विशाः समनमन्तपूर्वीरयमुग्रो विहव्यो यथा सत अगस्तिमन्त्रः कुम्भोऽवनिष्ठुर्जनिता शची भिर्जस्मिन्नगरे जोन्याङ्गर्भो अन्ताः लाशिर्व्यक्ताः शतधार उत्सोदुहेन कुम्भीस्वधाम पितृभ्यः कालिकामन्त्रः कन्या इव वहतु मे तवा उ अञ्जञ्जाना अभिचाकशीमि यत्र सोमाः सूयते यत्र जज्ञो घृतस्य धारा अभितत्पवन्ते लक्ष्मीमन्त्रः श्रीश्च ते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाणामुम्म इखाण सर्वलोकम् इखाण सरस्वती मन्त्रः पञ्चनद्याः सरस्वतीमपि यन्ति सस्रोतसाः सरस्वती तु पञ्चधासो देशे भवत्सरित पृथ्वी मन्त्रः स्योना पृथिविनो भवानृक्षरानिवेशनी यच्छानाः शर्म सप्रथाः अपां मन्त्रः अप्स्वग्ने सधिष्ठवसौखधीरनुरुध्यसे गर्भे संजायसे पुनः तेजो मन्त्रः अग्निन्दूतं पुरो दधे हव्यवाहमुपब्रुवे देवां आसादयादिह वायुमन्त्रः वातो वामनो वा गन्धर्वाः सप्तविंशतिः ते अग्रेष्वमयुञ्जंस्ते अस्मिन् जवमादधुः आकाशमन्त्रः जावाङ्कषा मधुमत्यश्विना सूनृतावती तया जज्ञं मिमिक्षतम् देवतापत्नी मन्त्रः तं पत्नीभिरनुगच्छेम देवाः पुत्रैर्भ्रातृभिरुतवाहिरण्यैः नाकं गृह्णानाः सुकृतस्य लोके तृतीये पृष्ठे अधिरोचने दिवाः समुद्रमन्त्रः समुद्रोऽसि नभस्वानार्द्रदानुः शम्भुर्मयो भूरभिमाब्बाहि स्वाहा मारुतोऽसि मरुताङ्गणाः शम्भुर्मयो भूरभिमाब्बाहि स्वाहा वस्यूरसि दुवस्वान् शम्भुर्मयो भूरभिमाब्बाहि स्वाहा पर्वतमन्त्रः प्रपर्वतस्य वृषभस्य पृष्ठान्नावश्चरन्ति स्वसि च इयानाः
ता आववृत्रन्नधरागुदक्ता अहिं बुध्न्यमनुरीयमाणाः विष्णोर्विक्रमणमसि विष्णोर्विक्रान्तमसि विष्णोः क्रान्तमसि संवत्सरमन्त्रः संवत्सरोऽसि परिवत्सरोऽसि दावत्सरोऽसीद्वत्सरोऽसि वत्सरोऽसि उखसस्ते कल्पन्ता महोरात्रास्ते कल्पन्ता मर्धमासास्ते कल्पन्ता मासास्ते कल्पन्तामृतवस्ते कल्पन्ताग्निसंवत्सरस्ते कल्पताम् प्रेत्या एत्यै सञ्चाञ्च प्रचसारय सुपर्णचिदसितया देवतयाङ्गिरस्वध्रुवाः सीद षड्ऋतुमन्त्राः तत्रादौ वसन्तऋतुमन्त्रः वसन्तेन ऋतुना देवा वसवस्त्रिवृतास्तुताः रथन्तरेण तेजसा हविरिन्द्रेभ्यो दधुः ग्रीष्मऋतुमन्त्रः ग्रीक्ष्मेण ऋतुना देवा रुद्राः पञ्चदशे स्तुताः बृहता जशसा बलगुंहविरिन्द्रेभ्यो दधुः वर्षा ऋतुमन्त्रः वरेखाभिर्ऋतुनादित्यास्तो मे सप्तदशे स्तुताः वैरूपेण विषौजसा हविरिन्द्रेभ्यो दधुः शरद ऋतुमन्त्रः शारदेन ऋतुना देवा एकविगुंशऋभवस्तुताः वैराजेन श्रिया श्रियग्गुं हविरिन्द्रेभ्यो दधुः हेमन्त ऋतुमन्त्रः हेमन्तेन ऋतुना देवास्त्रिणवे मरुतस्तुताः बलेन शक्वरीः सहो हविरिन्द्रेभ्यो दधुः शिशिर ऋतुमन्त्रः शैशिरेण ऋतुना देवास्त्रयस्त्रिगुंषे मृतास्तुताः सत्येन रेवतीः क्षत्रगुंहविरिन्द्रेभ्यो दधुः मासमन्त्रः अर्धमासाः परुगुंखिते मासा आच्छन्तु शम्यन्तः अहोरात्राणि मरुतो बिलिष्टगुंसूदयन्तु ते पक्षमन्त्रः इमौ ते पक्षावजरौ पतत्रिणौ जाभ्याग्गुरक्षाग्गु स्यपहग्गुस्यग्ने ताभ्यां पते मसुकृतामुलोकञ्जत्र रेखयो जग्मुः प्रथमजाः पुराणाः शुक्लपक्षमन्त्रः अग्नेः पक्षतिर्वायोर्निपक्षतिरिन्द्रस्य तृतीया सोमस्य चतुर्थ्यदित्यै पञ्चमीन्द्राण्यै षष्ठी मरुताः मरुताग्गुसप्तमी बृहस्पते रष्टम्यर्जं नो नवमी धातुर्दशमीन्द्रस्यै कादशी वरुणस्य द्वादशी जमस्य त्रयोदशी कृष्णपक्षतिथिमन्त्रः इन्द्राग्न्योः पक्षतिः सरस्वत्यै निपक्षतिर्मित्रस्य तृतीया पाञ्चतुर्थी
निर्ऋत्यै पञ्चम्यग्निखो मायोः खष्टी सर्पाणाग्नु सप्तमी विष्णोरष्टमी पूष्णो नवमी त्वष्टुर्दशमीन् द्रस्यैकादशी वरुणस्य द्वादशी जम्यै त्रयोदशी द्यावा पृथिव्योर्दक्षिणपार्श्वं विश्वेखान् देवानामुत्तरम् दिनमन्त्रः अह्ने पारावताना लभते रात्र्यैषि चापूरहोरात्रयोः सन्धिभ्यो चतुर्मासेभ्यो दात्यौहान् संवत्सराय महताः सुपर्णान् नक्षत्रमन्त्राः तत्रादौ अश्विनी मन्त्रः जावाङ्कषा मधुमत्यश्विना सूनृतावती तया यज्ञं मिमिक्षतम् भरणीमन्त्रः जमायत्वा मखायत्वा सूर्यस्यत्वा तपसे देवस्त्वा सविता मध्वा नक्तु पृथिव्याः सग्मुस्पृशस्पाहि अर्चिरसि शोचिरसि तपोसि कृत्तिका मन्त्रः अग्निन्दूतं पुरो दधे हव्यवाहमुपब्रुवे देवाँ आसादयादिह रोहिणी मन्त्रः प्रजापतेन त्वदेतान्यन्यो अविश्वारूपाणि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तुभ्यग्मुष्याम पतयो रयीणाम् मृगशीर्षमन्त्रः सोमो धेनुग्गु सोमो अर्बन्तमाशुग्गु सोमो वीरं कर्मण्यं ददाति सादन्यं विदध्यग्गु सभेयं पितृश्रवणं जो ददाश तस्मै आर्द्रा मन्त्रः इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतीः यथाशमसद्विपदे चतुःपदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् पुनर्वसु मन्त्रः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्राः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् पुष्यमन्त्रः बृहस्पते अतियदर्जो अरेहाद्युमद्विभाति क्रतुमज्जनेखु यद्दीदयच्छवस ऋतप्रजात तदस्मासु द्रविणं धेहि चित्रम् आश्लेषा मन्त्रः नमोऽस्तु सर्पेभ्यो जे के च पृथिवीमनु जे अन्तरिक्षे जे दिवि तेभ्यः सर्पेभ्यो नमः मघामन्त्रः उदीरतामवर उत्परास उन्मध्यमाः पितराः सोम्यासः असुञ्ज ईयुरवृका ऋतज्ञास्ते नो वन्तु पितरो हवेखु पूर्वा फाल्गुनी मन्त्रः भगप्रणेतर्भग सत्यराधो भगे मान् धियमुदवाददन्नः भगप्रणो जनय गोभिरश्वैर्भगप्रणृभिर्नृवन्ताः स्याम उत्तरा फाल्गुनी मन्त्रः अर्जमणं बृहस्पतिमिन्द्रं दानाय चोदय
वाचं विष्णुगुं सरस्वती गुं सवितारं च वाजिनगुं स्वाहा। हस्तमन्त्रः उदुत्यञ्जातवेदसं देवं वहन्ति केतवः। दृशे विश्वाय सूर्यम्। चित्रामन्त्रः त्वष्टा तुरीपो अद्भुत इन्द्राग्नी पुष्टिवर्धना। द्विपदाच्छन्द इन्द्रियमुक्षा गौर्नव्वयो दधुः। स्वातिमन्त्रः वायुरगरे गाजज्ञप्रीः सा कङ्गन्मनसा जज्ञम्। शिवो नियुद्भिः शिवाभिः। विशाखामन्त्रः इन्द्राग्नि आगतगुं सुतङ्गीरभिर्नभो वरेण्यम्। अस्य पातं धिये खिताम्। अनुराधामन्त्रः नमो मित्रस्य वरुणस्य चक्षसे महो देवाय तद्रेतगुं सपर्जत। दूरे दृशे देवजाताय केतवे दिवसपुत्राय सूर्याय शग्गुं सत। ज्येष्ठामन्त्रः त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं शूरमिन्द्रम्। भयामि शक्रं पुरुहूतमिन्द्रगुं स्वस्ति नो मघवाधात्विन्द्राः। मूलमन्त्रः माता च ते पिता च ते ग्रं वृक्षस्य रोहताः। प्रतिलामीति ते पिता गभे मुष्टिमतगुं सजत। पूर्वाषाढामन्त्रः अपाधमदभिषस्ति रशस्ति हाथेन्द्रोद्युम्न्याभवत। देवास्त इन्द्रसख्याय जेमिरे बृहद्भानो मरुद्गण। उत्तराषाढामन्त्रः विश्वे देवास आगत शृणुताम इमग्गुं हवम्। एदम्बरेहिर्निखीदत उपयाम गृहीतोऽसि विश्वेभ्यस्त्वा देवेभ्य एकतेजो निर्विश्वेभ्यस्त्वा देवेभ्यः। श्रवणमन्त्रः विष्णोरराटमसि विष्णोः स्नप्त्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि। वैष्णवमसि विष्णवे त्वां। धनिष्ठामन्त्रः वसोः पवित्रमसि द्यौरसि पृथिव्यसि मातरिश्वनो घर्मोऽसि विश्वधा असि। परमेण धाम्नाद्रिगुं हस्वमाभार्माते यज्ञपतिर्भारेखीत। शततारकामन्त्रः वरुणस्योत्तम्भनमसि वरुणस्य स्कम्भसर्जनीस्थो वरुणस्य रेतसदन्यसि वरुणस्य रेतसदनमसि वरुणस्य रेतसदनमासीद। पूर्वाभाद्रपदामन्त्रः त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो अवयासि सिष्ठाः। जजिष्ठो बह्नितमाहाशो शुचानो अविश्वाद्वे खाग्गुंसि प्रमुमुग्ध्यस्मत। उत्तराभाद्रपदामन्त्रः अहिरिव भोगैः पर्जेति बाहुञ्जायाहेतिं परिबाधमानः।
हस्तघ्नो विश्वावयुना निविद्वान् पुमान् पुमागुंसं परिपातु विश्वताः रेवती मंत्रः ऊखन्तव्रते वयन्नरिख्येम कदाचन स्तोतारस्त इह स्मसि शीघ्र प्रसव मंत्रः एजतु दशमास्यो गर्भो जरायुणा सह जथायं वायुरेजति जथा समुद्र एजति एवायं दशमास्यो असृज्जरायुणा सह तुलसी प्रदान मंत्रः विष्णोरराटमसि विष्णोः स्नप्त्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा बिल्व प्रदान मंत्रः नमो बिल्मिने च कवचिने च नमो अब्बर्मिणे च बरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च सिन्दूरमन्त्रः सिन्धोरिव प्राध्वनेषु घनासोऽब्बातप्रमियाः पतयन्ति जह्वाः घृतस्य धारा अरुखो नब्बाजी काष्ठाभिन्दन्नूर्मिभिः पिन्वमानाः मातृमन्त्रौ माता च ते पिता च ते ग्रं वृक्षस्य रोहताः प्रतिलामीति ते पिता गभे मुष्टिमतगुंसयत माता च ते पिता च ते ग्रे वृक्षस्य क्रीडताः विवक्षत इव ते मुखं ब्रह्मन्मात्वं वदो बहु पितृमन्त्रः पितुन्नुस्तोखं महो धर्माणन्तविखीम् जस्य त्रितो व्योजसा वृत्रं विपर्वमर्दयत मित्रमन्त्रः मित्रस्य मा चक्षुखे क्षध्वमग्नयाः सगराः सगरास्थ सगरेण नाम्ना रौद्रेणानीकेन पातमाग्नयाः पिप्रेतमाग्नयो गोपायतमा नमो वोस्तु मामा हिग्गुंसिष्ट प्रजापतये पुरुषान्हस्ति न आलभते वाचे प्लुखींश्चक्षुखे मशकान् श्रोत्राय भृङ्गाः प्रजापतये चब्बाय वे च गोमृगो वरुणा यारण्यो मेखो जमाय कृष्णो मनुख्यराजाय मर्कटाः शार्दूलाय रोहिद्रेखभाय गवई क्षिप्रश्येन यवर्तिकानीलङ्गोः कृमिः समुद्राय शिशुमारोहिमवते हस्ती मंत्रः स्नानविधिमन्त्राः तत्रादौ तीर्थाभिमन्त्रण मन्त्रः उरुगुंहि राजा वरुणश्चकार सूर्याय पन्था मन्वेतवा उ अपदे पादा प्रतिधातवे करुतापवक्ता हृदयाभिधश्चित नमो अवरुणायाभिष्ठितो वरुणस्य पाशाः जलावर्तन मंत्रः सौत्रः जेते शतं वरुणजे सहस्रं जज्ञिया पाशा वितता महान्तः
तेभिर्नो अद्य सवितोत विष्णुर्विश्वे मुञ्चन्तु मरुतस्वर्काः। जलाञ्जलिग्रहणमन्त्रः। सुमित्रियान आप ओखधयाः सन्तु दुर्मित्रियास्तस्मै सन्तु जोस्मान् द्वेष्टिजञ्चव्वयन् द्विक्माः। तीर्थ नमस्कार मंत्रः। इदं विष्णुर्विचक्रमेत्रेधानि दधे पदम् समूढमस्य पाग्गुसुरे स्वाहा। स्नानमन्त्रः। आपो अस्मान्मातराः शुन्धयन्तु घृतेन नो घृतप्वाः। पुनन्तु विश्वगुंहिरिप्रं प्रवहन्ति देवीरुदिदाभ्याः। शुचिरापूत एमि गोमया विलेपनमन्त्रः। मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखाः। मानो वीरान् रुद्रभामिनो बधीरेह विखमन्ताः। सदमित्वा हवामहे। भस्मलेपनमन्त्रः। प्रसद्य भस्मनाजो निमपश्च पृथिवीमग्ने। सग्गुंसृज्य मात्रेभिष्ट्वन् ज्योतिष्मान् पुनरासदाः। पुनर्मार्जनमन्त्राः। इमं मे वरुणश्रुधी हवमद्या च मृडय त्वामवस्युराचके। तत्त्वाजामि ब्रह्मणा वन्दमानस्तदा शास्ते जजमानो हविर्भिः। अहेडमानो अवरुणे हवोद्युरुषग्गुं समान आयुः प्रमोखीः। त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो अवयासि सिष्ठाः। जजिष्ठो बह्नितमः शोषुचानो अविश्वाद्वेखाग्मुसि प्रमुमुग्ध्यस्मत्। सत्वन्नो अग्ने वमो भवोतीनेदिष्टो अस्या उखसोऽव्यष्टौ। अवयक्ष्वनो अवरुणगुंरराणो अव्वीहि मृडीकगुं सुहवो न एधि। मापो मौखधीरेहिगुंसीर्धाम्नो धाम्नो राजंस्ततो वरुणनो मुञ्च। जदाहुरघ्न्या इति वरुणे तिशपामहे ततो वरुणनो मुञ्च। उदुत्तमं वरुणपाशमस्मदवाधमं विमध्यमघुषरथाय। अथाव्ययमादित्यव्रते तवानागसो अदितये स्याम। मुञ्चन्तु माशपथ्यादथो वरुण्यादुत। अथो जमस्य पडवीशात् सर्वस्माद्देव किल्बिखात्। अवभृथ निचुं पुणनिचेरुरसि निचुं पुणाः। अवदेवैर्देव कृतमेनो यासिखमवमर्त्यैर्मर्त्यकृतं। पुरुरावणो देवरिखस्पाहि। इदमापाः प्रवहतावद्यञ्च मलञ्च जत। जच्चाभिदुद्रोहानृतं जच्च शेपे अभिरुणम्। आपो मा तस्मादेन साः पवमानश्च मुञ्चतु।
हविखमतीरिमा आपो हविखमां आविवासति हविखमां देवो अध्वरो हविखमां अस्तु सूर्याः देवीरापो अपान्नपाद्यो व ऊर्मिरे हविख्य इन्द्रियावान्मदिन्तमः तन्देवेभ्यो देवत्रा दत्त शुक्रपेभ्यो जेखां भागस्थ स्वाहा कारेखिरसि समुद्रस्य त्वाक्षित्या उन्नयामि समापो अद्भिरगमत समोखधीभिरोखधीः अपो देवा मधुमतीरगृभ्नन्नुर्जस्वती राजस्वश्चितानाः जाभिर्मित्रावरुणावभ्यखिञ्चन्याभिरिन्द्रमनयन्नत्यरातिः द्रुपदादिव मुमुचानाः स्विन्नाः स्नातो मलादिव ऊतं पवित्रेणेवाज्यमापाः शुन्धन्तु मैनसाः शन्नो देवीरभिष्टय आपो भवन्तु पीतये शञ्जोरभिस्रवन्तु नः अपाग्गुरसमुद्वय सग्गुं सूर्ये सन्तग्गुं समाहितम् अपाग्गुरसस्य जोरसस्तम्भो गृह्णाम्युत्तममुपया मगृहीतोऽसीन्द्रायत्वा गृह्णाम्ये खतेजो निरिन्द्रायत्वा जुष्टतमम् अपो देवीरूपसृज मधुमतीरयक्ष्माय प्रजाभ्यः तासामास्थानादुज्जिहतामोखधयाः सुपिप्पलाः पुनन्तु मा पितराः सोम्यासाः पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुखा पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुखा विश्वमायुर्व्यष्णवै अग्न आयुगुखि पवस आसुवोर्जमिखञ्चनः आरे बाधस्वदुच्छूनाम् पुनन्तु मा देवजनाः पुनन्तु मनसा धियाः पुनन्तु विश्वा भूतानि जातवेदाः पुनीहि मा पवित्रेण पुनीहि मा शुक्रेण देवदीद्यत अग्ने क्रत्वा क्रतूरनु जत्ते पवित्रमर्चिख्यग्ने विततमन्तरा ब्रह्म तेन पुनातु मा पवमानाः सो अद्यनाः पवित्रेण विचरे खणिः जहापोता स पुनातु मा उभाभ्यां देव सविताः पवित्रेण सवेन च मां पुनीहि विश्वताः वैश्वदेवी पुनति देव्यागाद्यस्यामिमा बह्व्यस्तन्वोऽब्बीतपृष्ठाः तया मदन्ताः सधमादे खुब्बयज्ञुष्यामपतयोरयीणाम् नाभेरूर्ध्वभागमार्जनमन्त्रः चित्पतिर्मा पुनातु देवो मा सविता पुनात्वच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः
तस्य ते पवित्रपते पवित्रपूतस्य जत्कामः पुने तच्छकेयम् नाभे रथो भागमार्जनमन्त्रः वाक्पतिर्मा पुनातु देवो मा सविता पुनात्वच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपूतस्य जत्कामः पुने तच्छकेयम् सर्वांगमार्जन मंत्रः अपामार्गैः मार्जनमन्त्रः अपाघमपकिल्बिखमपकृत्यामपोरपः अपामार्गत्वमस्मदपदुः क्वप्न्यग्गुंसुव दूर्वाभिर्मार्जनमन्त्रः काण्डात् काण्डात् प्ररोहन्ति परुखाः परुखस्परि एवानो दूर्वे प्रतनुसहस्रेण शतेन च अघमर्षणमन्त्रः आयङ्गौः प्रश्निरक्रमीदसदन्मातरं पुराः पितरं च प्रयन् स्वाहा प्राणप्रतिष्ठामन्त्राः समुद्रस्य त्वावकयाग्ने परिव्ययामसि पावको अस्मभ्यग्गुं शिवो भव हिमस्य त्वाजरायुणाग्ने परिव्ययामसि पावको अस्मभ्यग्गुं शिवो भव उपजमन्नुपवेतसेवतरनदीख्वा अग्ने पित्तमपामसि मण्डूकिता भिरागहि सेमन्नो जज्ञं पावकवर्णग्गु शिवं क्रेधि अपामिदन्ययनग्गु समुद्रस्य निवेशनम् अन्यांस्ते अस्मत्तपन्तु हेतयाः पावको अस्मभ्यग्गुं शिवो भव अग्ने पावकरोचिखामन्द्रया देवजिह्वया आदेवान् वक्षिजक्षि च सनः पावकदीदिवोऽग्ने देवाँ इहावः उपजज्ञग्गुं हविश्चनाः पावकया जष्टितयन्त्या कृपाक्षा मन्रुरुच उखसो न भानुना तूर्बन्नयामन्नेतशस्यनूरण आयो घृणेन तत्रिखाणो अजराः नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्चिखे अन्यांस्ते अस्मत्तपन्तु हेतयाः पावको अस्मभ्यग्गुं शिवो भव नृखदेव्येडप्सुखदेव्येड् बरेहिखदेव्येड् वनसदेव्येड् स्वर्विदेव्येट् जे देवा देवानां जज्ञिया जज्ञियानाग्गु संवत्सरीणमुपभागमासते अहुतादो हविखो जज्ञे अस्मिन् स्वयं पिबन्तु मधुनो घृतस्य जे देवा देवेक्वधिदेवत्वमा यन्ने ब्रह्मणः पुर एतारो अस्य जेभ्यो न रेते पवते धाम किंचन न ते दिवो न पृथिव्या अधिष्णुखु प्राणदा अपानदाव्यानदावर्चोदावरिवोदाः अन्यांस्ते अस्मत्तपन्तु हेतयाः
पावको अस्मभ्यग्गुं शिवो भव। अयं पुरो भुवस्तस्य प्राणो भौवायनो अब्बसन्ताः प्राणायनो गायत्री वासन्ती गायत्र्यै गायत्रं गायत्रा दुपाग्गुषुरूपाग्गुषोस्त्रिवृत्रिवृतो रथन्तरं वसिष्ठ रेखिः प्रजापतिगृहीतया त्वया प्राणं गृह्णामि प्रजाभ्यः। अयं दक्षिणा विश्वकर्मा तस्य मनो वैश्वकर्मणं ग्रीक्ष्मो मानसस्त्रिष्टुब्ग्रैक्ष्मी त्रिष्टुभाः स्वारगुस्वारा दन्तर्जामोऽन्तर्जामात् पञ्चदशाः पञ्चदशाद् बृहद्भरद्वाज रेखिः प्रजापतिगृहीतया त्वया मनो गृह्णामि प्रजाभ्यः। अयं पश्चाद्विश्वव्यचास्तस्य चक्षुर्वैश्वव्य च संवरेखाश्चाक्षुख्यो जगति बारेखी जगत्या ऋक्सम मृक्समाच्छुक्राः शुक्रात् सप्तदशाः सप्तदशाद्वैरूपञ्जमदग्निर्रेखिः प्रजापतिगृहीतया त्वया चक्षुर्गृह्णामि प्रजाभ्यः। इदमुत्तरात् स्वस्तस्य श्रोत्रग्गुं सौवग्गुं शरच्छ्रौत्र्यनुष्टुप्शारद्यनुष्टुभ ऐडमैडान्मन्थी मन्थिन एकविग्गुंश एक विग्गुंशाद्वैराजं विश्वामित्र रेखिः प्रजापतिगृहीतया त्वया श्रोत्रं गृह्णामि प्रजाभ्यः। इयमुपरिमतिस्तस्यैवाङ्मात्या हेमन्तोऽब्बाच्चाः पङ्क्तिरेहैमन्ती पङ्क्त्यै निधनवन्निधनवत आग्रयण आग्रयणात्रिणवत्रयस्त्रिगुंशौ शाभ्याग्गुंशाक्वररैव ते विश्वकर्म रेखिः प्रजापतिगृहीतया त्वया वाचं गृह्णामि प्रजाभ्यो लोकन्ता इन्द्रम् मनोजूतिर्जुखतामाज्यस्य बृहस्पतिर्जज्ञमिमन्तनोत्वरिष्टं जज्ञगुंसमिमं दधातु विश्वे देवास इह मादयन्तामों प्रतिष्ठ पञ्चगव्यमन्त्राः गायत्री मन्त्रः आप्यायस्व समेतु ते विश्वताः सोमवृष्ण्यं भवाब्बाजस्य संगथे दधिक्रावणो अकारिखं जिष्णोरश्वस्य बाजिनः सुरभिनो मुखाकरत्प्रण आयुगुखितारिखत घृतं मिमिक्षे घृतमस्य जो निर्घृते श्रितो घृतं वस्य धाम अनुख्वधमावहमादयस्व स्वाहा कृतं वृख भवक्षि हव्यम् देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् भूशुद्धिमन्त्रः महीद्यौः पृथिवी च न इमं यज्ञं मिमिक्षताम् पिप्रेतान्नो भरीमभिः भूमिपूजनमन्त्रः
भूरसि भूमिरस्यादितिरसि विश्वधाया विश्वस्य भुवनस्य धर्त्री पृथिवीं यच्छ पृथिवीन्द्रिगुंह पृथिवीं मा हिग्गुंसीः कूर्मपूजनमन्त्रः यस्य कूर्मो गृहे हविस्तमग्ने वर्धयात्वम् तस्मै देवा अधिब्रवन्नयं च ब्रह्मणस्पतिः अभिग्रहणमन्त्रः देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् आददेदित्यैरास्नासि खननमन्त्रः मावोरिखत्खनिताजस्मै चाहं खनामि वाह द्विपाच्च तुक्पादस्मा कग्गुं सर्वमस्त्वनातुरम् जलसेच